ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಅಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಗೌರಿ ಹಬ್ಬದ ಶುಭಾಶಯಗಳು. ಎಲ್ರಿಗೂ ಕೂಡ ಸ್ನೇಹಿತರೆ, ನಿಮ್ಮೆಲ್ರಿಗೂ ತಾಯಿ ಮಹಾಗೌರಿಯ ಪೂರ್ಣ ಕರುಣಾ ಕೃಪಾ ಕಟಾಕ್ಷ ನಿಮ್ಮೆಲ್ಲರ ಮೇಲೂ ಇರಲಿ ಅಂತ ಹೇಳಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಬನ್ನಿ. ಇವತ್ತು ವಿಶೇಷವಾದಂಥ ಗೌರಿಯ ಸ್ವರ್ಣ ಗೌರಿಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮ ಸ್ತೋತ್ರದಲ್ಲಿ ಆಯ್ದಂಥ ಒಂದು ಶ್ಲೋಕವನ್ನು ಇವತ್ತು ನಿಮಗೋಸ್ಕರ ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಇದ್ದೇನೆ. ಕೇಳಿಸ್ಕೊಳ್ಳಿ. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्. ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं
वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां
विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओंकारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं
वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्। ओङ्कारात्मकपद्मसद्मरसिकां
विश्वात्मिकां व्यापिकां पद्मालङ्कृतदक्षपाणिमपरं दण्डात्मकं बिभ्रतीं भक्ताभीष्टमनन्तमद्वयसुखं नित्यं परं तन्वतीं वन्दे तां शिववल्लभां भगवतीं गौरीं जगन्मातरम्।